आपका फिर से स्वागत है। आज हम आपको भगवान विष्णु का दिव्य मंत्र सुनाने जा रहे हैं। प्रिय भक्तों, भगवान विष्णु के इस मंत्र के जाप से आप देखेंगे कि आपकी सभी मनोकामनाएं पूर्ण होंगी तथा भगवान विष्णु की कृपा से आपके ऊपर अथाह धन की वर्षा होगी। आपके व्यापार और कारोबार में बहुत अधिक बढ़ोतरी होगी। आप इतनी तरक्की करेंगे जितना आपने कभी सपने में भी नहीं सोचा होगा। प्रिय भक्तों, ये भगवान विष्णु का बहुत ही शक्तिशाली दिव्य मंत्र है। जिस किसी ने भी इसका जाप किया उसकी सभी मनोकामनाएं पूर्ण हुई है। विश्वास नहीं तो आजमा के देख लें, आप देखेंगे आपकी सभी इच्छाएं पूर्ण होंगी। तो चलिए जानते हैं भगवान विष्णु का वो दिव्य मंत्र। उससे पहले यदि आप मेरी इस वीडियो को लाइक नहीं किया तो लाइक कर दें और चैनल पर नए हैं तो चैनल को सब्सक्राइब करना बिल्कुल ना भूलें। प्रिय भक्तों, इस बात का खास ध्यान रखें कि भगवान विष्णु के इस मंत्र का जाप पूरे सच्चे मन से तथा 108 बार पूर्ण करें, तभी आपको इसका पूर्णतः लाभ मिलता है, अन्यथा नहीं। मंत्र देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि बृहस्पतिं। देवानाम च ऋषीणाम च गुरुकाञ्चन सनिद्रभं बुद्धिभूतं त्रिलोकेशतं नमामि
देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसनिद्रुभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां
बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेषु तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं
देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं। देवानां च
ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिभूतं